दान्तस्य अन्तो जनप्रियः परिशिष्ट सर्वभक्तानां सर्वदा धनदोवरः पद्माकार मंडले ओम विश्वक्सेन आवाहयामि शांतमावाहयामि हरमावाहयामि अमितमावाहयामि नित्यानपायनमावाहयामि सूत्रवतीजयामावाहयामि विश्वक्सेनाय नमः इदमासनम् पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि दिव्यश्रीचंदनमालेपयामि पुष्पाणि समर्पयामि धूपमाग्रापयामि विश्वक्सेनाय नमः धूपमाग्रापयामि दीपं दर्शयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि फलोपहारं निवेदयामि पानीयं समर्पयामि तांबूलं समर्पयामि कर्पूर नीराजनं दर्शयामि विश्वक्सेनाय नमः कर्पूर नीराजनं दर्शयामि सर्वोपचारान् समर्पयामि अस्मिन् कुंभे वरुणमावाहयामि पचेदसमावाहयामि रक्तांबरदरमावाहयामि आदिस्पदिमावाहयामि वरुणस्य इदमासनौ वरुणाय नमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि दिव्यश्रीचंदनमालेपयामि पुष्पाणि समर्पयामि वरुणाय नमः धूपमाक्रापयामि वरुणाय नमः धूपमाक्रापयामि वरुणाय नमः दीपं दर्शयामि वरुणाय नमः अर्घ्यं समर्पयामि आचमनीयं समर्पयामि फलोपहारं निवेदयामि पानीयं समर्पयामि तांबूलं समर्पयामि कर्पूर नीराजनं दर्शयामि सुधीश्वराय विद्महे पादहस्ताय धीमहि तन्नो वरुण प्रचोदयात् वरुणाय नमः सर्वोपचारान् समर्पयामि वाच्यताम् कुरुष्व अस्तु प्रियतां प्रजापतिः आत्मानं पुनते सदा पापमान्यपुनन्तु मां ततोद्यामगो हिरण्मयो कोतं ब्रह्म पुनीमहे सोमस्वस्यावरुणस्समीत्या जातवेदा मोर्चयञ्च पुनातु गातो यज्ञाय दैवी स्वस्तिरस्तु नः ऊर्ध्वञ्च गातुमेषिणो सञ्चतुष्पदे प्राच्यान् दिशि देवा ऋत्विजमार्जयन्तान् दक्षिणायां दिशि माता पितरोमार्जयन्तां प्रतीच्यान् दिशि गृहा पशवोमार्जयन्तां प्रतीच्यान् दिश्यापवोतदयो वनस्पतयो मार्जयन्तां भूर्तायान् दिशि यज्ञसंवत्सरो यज्ञवतरमार्जयन्ताम् अधोदरादरेर्नागे एभ्यो मार्जयन्तां वरुणाय नमः विश्वक्सेनाय नमः पुनःपाद्यमर्घ्यमाचमणीयं समर्पयामि सर्वोपचारान् समर्पयामि यदा सुखमिदा स्थानं प्रवेशयामि शोभनार्थं कल्याण वेङ्कटेश्वर स्वामिन् उत्सोभिन्न विशेष स्नपन कर्माङ्गम् ओम अग्निमीले पुरोहितं यज्ञस्य देवमृत्वजो होता आरण्डत्न दातामं मधुनुग्वेदमावाहयामि सन्नो देवीरभिष्टय आपो भवन्तु भीतये संयोरभिस्रवन्तु क्षीरे अधर्ववेदमावाहयामि इषेत्वोर्जयत्वा बाजवस्तो बाजवस्ता देवो वत्सविता प्रार्थयतु श्रेष्ठतमाय कर्मणि दत्ने यजुर्वेदमावाहयामि श्रिये दात श्रिय आनिर्याय श्रियं वयो जयतुभ्यो ददाति श्रियं वसानां दत्तमायन् भवन् सच्चा समिता हरिद्रायां श्रियमावाहयामि मेदिनी देवी वसुन्धरा स्याद् वसुधा देवी वासवी ब्रह्मवत्यधपितृणां सोत्रं विष्णुर्मण गन्धे पृथिवीमावाहयामि वसन्ते ऋतूनावाहयामि आवाहितदेवताभ्यो नमः इदमासनं पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि औपचारिकस्नानं समर्पयामि प्लोतवस्त्रोत्तरीयाभरणालङ्करणार्थमक्षतान् समर्पयामि दिव्यश्रीचन्दनमालेपयामि पुष्पाणि समर्पयामि धूपमाग्रापयामि दीपं दर्शयामि दीपं दर्शयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि फलोपहारं निवेदयामि पानीयं समर्पयामि ताम्बूलं समर्पयामि
కర్పూర నీరాజనం దర్శయామి. గోట్ మేడం సర్వోపచారాన్ సమర్పయామి. కళ్యాణ నిధయే నిధయేర్ధినాం శ్రీవేంకట నివాసాయ శ్రీనివాసాయ తే నమః. అఖిల భువన జన్మ స్థేమ భంగాది లీలే వివిధ వివిధ భూత వ్రాత రక్షైక దీక్షే శృతి శిరసి విదీప్తే బ్రహ్మణి శ్రీనివాసే భవతు మమ పరస్మిన్ సేముషి భక్తి రూపాః. అద్య పూర్వోక్త ఏవం గుణ విశేషణ విశిష్టాయాం అస్యాం సుభతిదౌ అస్య దేవదేవస్య అఖిలాండకోటి బ్రహ్మాండ నాయకస్య శ్రియః పతే పురుషోత్తమ అస్య అగణిత నేవ దివ్య అవతారక అస్య శ్రీ భూ నీళ కరకమల సంవాఖ్య మాన చరణ నళిన యుగలస్య సేవ్యమాన ముని జన హృదయ అరవింద నివాస రసికస్య శ్రీ లక్ష్మీ పద్మావతి సమేత కళ్యాణ వెంకటేశ్వర స్వామినః ప్రీత్యర్థం. శ్రీ కళ్యాణ వెంకటేశ్వర స్వామినః నిత్యోత్సవ వారోత్సవ పక్షోత్సవ మాసోత్సవ అయనోత్సవ సంవత్సర ఉత్సవాదౌ జ్ఞాన అజ్ఞానార్థం వా సంభవత్ మంత్రలోప తంత్రలోప ద్రవ్యలోప కాలలోప శ్రద్ధాలోప న్యూనాతి రిక్త దోష నివృత్త్యర్థం సర్వ దోష శమనార్థం ప్రాయశ్చిత్త క్రియమాణ రూపం త్రిధినాత్ ప్రయధ్వర పవిత్రోత్సవ కర్మాంగం తృతీయ దివసే ఉత్సవబింబ విశేష స్నపన కర్మాంగం ఏతత్ కర్మణి శ్రీ కళ్యాణ వెంకటేశ్వర స్వామినః అనుగ్రహ సిత్యర్థం మమ మనోవాంఛ క్రియా సిత్యర్థం. శ్రీ కళ్యాణ వెంకటేశ్వర స్వామినః అనుగ్రహేణ మమ కుటుంబానాం సర్వ రక్షణార్థం స్వామిన్ ప్రీతయే ఏతత్ కర్మణి. వైఖానస దివ్య భగవచ్చాస్త్ర ప్రోక్తేన ఆచార్య ముఖేన గోత్రం చెప్పండి. ఆరోగ్య
ऐश्वर्याणाम् अभिवृद्ध्यर्थं रेचरलगोत्रस्य वरलक्ष्मीनाम्न्याः ऐश्वर्याणाम् अभिवृद्ध्यर्थं एतत् कर्मणि आचार्य मुखेण अहम् कारयिष्ये सर्वं श्रीनिवास अर्पणमस्तु वाद्यम् आयुष्मती उत्तरोत्तराभिवृद्धिरस्तु वेङ्कटरमणानुग्रह पवित्रं पापनाशनं सर्वकार्यशुभावहं विष्णुसायुज्यं वन्दे शतशान्तिं प्रयच्छ मे Thank you.
सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद सभूमिं विश्वतो वृत्त्वा दशाङ्गुलम् पुरुष एवेदगो सर्वम् यद्भूतं यच्च भव्यम् भूतामृतत्वस्येष नः यदन्नेनातिरोहति एतावानस्य महिमा अतोऽज्यायागुश्च पुरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोऽर्ध्व उदयेत् पुरुषः पादोऽस्येह भवात् पुनः विश्वं व्यक्रामत् शनानशने अभि तस्माद्विराड जायत विराजो अधिपुरुषः जातो अत्यरिच्यत पश्चाद्भूमिमथो पुरः पुरुषेण हविष देवा यज्ञमतन्वत अस्यासीदाज्यम् ग्रीष्मयुद्धमशरद्धविः सप्तास्यासन् परिधयः सप्तसमिधः कृताः यद्यज्ञन्तन्वानाः अबध्नन् पुरुषं पशुम् यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च ये यज्ञात् सर्वहुतः संभृतं पृषदाद्यम् अशोकस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये यज्ञात् सर्वहुतः ऋचः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्मात् यदुस्तस्मादजायत मादश्वजायन्त ये केचो भयादतः वह जज्ञिरे तस्मात् तस्माज्जाता अजावयः पुरुषं व्यदधो अतुधाव्यकल्पयन् मुखं किमस्य कौ बाहु भावोरूपादावुच्यते ब्रह्मणस्य मुखमासीत् बाहुराजन्यः कृतः तदस्य यद्मै स्यः अध्यागुंशो द्र अजायत रमा मनसो जातः चक्षो सूर्य अजायत आदिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत आसीदन्तरिक्षम् शीर्ष्णोद्यौः समवर्तत तथा लोकागुम् अकल्पयन् अहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे रूपानि रूपानि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रदिशश्च तस्रः एवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते येन यज्ञमयजन्त देवा तानि धर्माणि
प्रथमान्यासन् अनेकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः अभ्यः सम्भूतः पृथिव्यैरसः च विश्वकर्मणः समवर्तताधीः त्वष्टविदधः द्रौपमीति पुरुषस्य विश्वमाजानमग्रे दाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् एवं विद्वानमृत इह भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेधसः देवेभ्य आतपति देवानां पुरोहितः भूर्भुवो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे श्च ते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्रनिरूपम् अश्विनौ व्यात्तम् इष्टं मनिषाणा अमुं मनिषाणा मनिषाणा सहस्रशीर्षं देवं विश्वाक्षं विश्वशंभुवं विश्वनारायणं देवमक्षरं परमं प्रभुं विश्वतः परमं नित्यं विश्वनारायणगुं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतम् कविः संतापयति स्वं देहमापादतलमस्तकम् तस्य मध्ये वह्निशिखा अनीयो व्यवस्थितः नीलतो यदमध्यस्था विद्युल्लेखे बभास्वरा शिखाया मध्ये परमात्मा व्यवस्थितः ब्रह्मासेन्द्रस्वरः परम स्वराट् ऋतगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमः ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोर्नुकं वीर्यानि
प्रवोचं यः पार्थिवानि विभमे रजागुंसि यो अस्कभायदुत्तरगुं सधस्थं विचक्रमानस्त्रेदोर्गा यो विष्णारराटमसि विष्णो पृष्ठमसि विष्णो स्यप्रेस्तो विष्णो स्योरसि विष्णो रुद्रमसि वैष्णवमसि विष्णवे त्वास्य प्रियमभिपादास्य नरो यत्र देवयवो मदन्ति क्रमस्य स एव दुरित्ता विष्णो पदे परमे मध्व उत्सह विष्णुस्तव देवीर्याय मृगो न भीमः कुचरो गिरिष्ठा यस्योरिषु त्रिषु विक्रमणेषु अधिक्षियन्ति भुवनानि विश्वा ते महित्वमन्वश्नुवन्ति विद्मरजसे पृथिव्या विष्णो देवत्वं परमस्य वित्से क्रमे पृथिवीमेश एता क्षेत्राय विष्णुर्मनुषे दशस्यन् कुरुक्षितिगुं सुजनिमा चकार देव पृथिवी मेष एता विचक्रमे शदर्च सम्महित्वा विष्णुरस्तु तव स्थवीयान् केशग्नह्यस्य स्थविरस्य नाम देवावन्तु नो यत विष्णुर्विचक्रमे पृथिव्याः सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेतानि दधे पदं समूढमस्य पागुं सुरे पदा विचक्रमे विष्णुर्गोपा पदाभ्यः ततो धर्माणि धारयन् तयतो व्रतानि पस्पशे इन्द्रस्य युज्यः सखा विष्णो परम पदगु सदा पश्यन्ति सुरजः दिवि वचक्षुराततम् प्रसो विपन्यव जागृवागुन्दते विष्णोर्यत्परमं पदम् हिरण्यवर्ण हरिणीम् सुवर्णरजतस्रज चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावह महावह जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं विन्दे यङ्गामश्वं पुरुषानहम् अश्वपूर्वान् रथमत्या हस्तिनादप्रबोधिनी श्रियं देवीमुपह्वये श्रीर्मा देवीर्जुषताम् स्मितम् हिरण्यप्राकारमात्राञ्ज्वलन्तीं द्रप्ताम् अर्पयन्ते पद्मे स्थिताम् पद्मवर्णान्तामिहोपह्वये श्रियम्
चंद्रं प्रभासं यदसाज्वलंतीं सृजं लोके देवजुष्ट मुदारा तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर् मे नश्यतां त्वां वृणे आदित्यवर्णे तपसो धिजातो वनस्पतस्तव वृक्षोद बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसख प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे लक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान्निर्णुद मे गृहात् द्वारं दुराधर्षां नित्यपुष्टां करिषिणी ईश्वरी गुं सर्वभूतानां तामिहोपह्वये श्रियम् मम कोटिं वाचः सत्यमसीमहे पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः तमेन प्रजाभूत मयि सम्भवकर्तम श्रियं वासय मे कुले मातरं पद्ममालिनी पापस्रजन्तस्मृतानि च क्लेदवसमे गृहे निच देवीं मातरं श्रियं वासय मे कुले द्रायः करिणीयष्टिं पिङ्गलां पद्ममालिनी चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः पुष्करिणीं पुष्टिं सुवर्णां हेममालिनी सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः महावः जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहं पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मनराजदाक्षे विश्वप्रिये विष्णुमनोनुकूले त्वत् पादपद्मं मयि सन्निधत्स्व श्रिया निरीयाय श्रियं वयो जरितृभ्यो ददाति श्रियं वसानामृतत्वमायन् भवन्ति सद्यः समिथमितद्रौ सन्ततमृचावषट्कृत्यं सन्दत्यै सन्धीयते प्रजया पशुभिः एवं वेद ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि लक्ष्मी प्रचोदयात्
महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। धराय विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात्। सुवन्ति श्रवणमृतस्य गोपा पुण्यामस्यावुपशृणोमि वाचम् महेन्द्रीं विष्णुपत्नीमधुर्याम्। Thank you.
प्रयच्छ प्रयच्छ